श्री सौंदर्य लहरी श्लोकास 81-85। अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितंब प्राग्भारस्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्याम् ऊरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्याम् प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौगिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृत यदग्रे दृश्यन्ते दशशरफला पादयुगली नखाग्रच्छद्मानसुरमकुट शाणैकनिशिताः श्रुतीनां मूर्धानो दधति तव यौ शेखरतया मामाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोः पाद्यं पाथ पशुपतिजटाजूट तटिनी ययोर्लाक्षालक्ष्मीररुणहरि चूडामणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयोः तावास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत् यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवन कंकेलितरवे